ॐ श्रीगुरुभ्यो नमः। हरिः ओम्। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। अथ श्रीदक्षिणामूर्त्यष्टकम्। विश्वन्दर्पणदृश्यमाननगरी तुल्यन्निजान्तर्गतम् पश्यन्नात्मनि मायया बहिरिवोद्भूतै यथा निद्रया। यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयम् तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। बीजस्यान्तरिवाङ्कुरो जगदिदं प्राङ्निर्विकल्पं पुनः मायाकल्पितदेशकालकलना वैचित्र्यचित्रीकृतम् मायावीव विजृम्भयत्यपि महायोगीव यस्वेच्छया। तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। यस्यैव स्फुरणं सदात्मकमसत्कल्पार्थकं भासते साक्षात् तत्त्वमसीति वेदवचसा यो बोधयत्याश्रितान् यत् साक्षात्करणाद् भवेन पुनरावृत्तिर्भवाम्भोनितौ धौ तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। नानाचित्रघटोरसिस्तमः महादीपप्रभाभास्वरं ज्ञानैयस्तचुचक्षुरादिकरण द्वारा बहिस्पन्दते जानामीति तमेव भान्तमनुभात् एतत् समस्तं जगत् तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। देहं प्राणमभीन्द्रियाण्य यपि चलां बुद्धिं च शून्यौ विदुः स्त्रीबालान्दजडोपमास्त्वं वहमिति भ्रान्ता भृशौ वादिनः मायाशक्तिविलासकल्पितमहा व्योमोहसंहारिणे तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। रागोग्रस्तदिवाकरेन्दुसदृशो मायासमाच्छादनात् सन्मात्रः करुणोपसङ्करणतो यो भूत्सुप्तः पुमान् प्रागस्वाप्समिति प्रबोधसमये यः प्रत्यभिज्ञायते तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। बाल्यादिष्वपि जाग्रदादिषु तथा सर्वास्वस्थास्वपि व्यावृत्तास्वनुवर्तमानमहमित्यन्तः स्फुरन्तं सदा
स्वात्मानं प्रकटीकरोति भजता यो मुद्रया भद्रया तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये विश्वं पश्यति कार्यकारणतया स्वस्वामि सम्बन्धतः शिष्याचार्यतया तथैव पितृपुत्रात्यात्मानभेदतः स्वप्ने जागृति वा य एष पुरुषो माया परिभ्रामितः तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये भूरम्बांस्य नलो नीलोऽम्बरमहर्नाथो हिमांशु पुमान् इत्याभाति चराचरात्मकमिदयस्यैव मूर्त्यष्टकम् नान्यत् किञ्चन विद्यते विमृशता यस्मात् परस्मात् विभो तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये सर्वात्मत्वमिति स्फुटीकृतमिदै यस्मादमुष्मिन् स्तवे तेनास्य श्रवणात् तदर्थमनता ध्यानात् च सङ्कीर्तनात् सर्वात्मत्वमहाविभूतिसहितं स्यादीश्वरत्वं स्वतः सिद्ध्येतत् पुनरष्टधा परिणतं चैश्वर्यमव्याहतं सिद्ध्येतत् पुनरष्टधा परिणतं चैश्वर्यमव्याहतम् इति श्रीमत्परमहंस परिव्राजकाचार्यस्य श्रीगोविन्द भगवत् पूज्य पादशिष्यस्य श्रीमच्छङ्कर भगवतः कृतौ श्रीदक्षिणामूर्त्यष्टकं सम्पूर्णम् श्री शंकर भगवत्पाद विरचित सौन्दर्यलहरी कर्त्रे सर्वमङ्गलदायिने शङ्कराचार्यवर्याय यतिराजाय ते नमः शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वामाराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति तनीयां सम्पांसुं तव चरणपङ्केरुहभवम् विरिञ्चः सञ्चिन्वन् विरचयति लोकानविकलम् वहत्येनं शौरिः कथमपि सहस्रेण शिरसां हरः संशुभ्यैनं भजति भसितोद्धूलनविधिम् अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तबकमकरन्दस्रुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति वदन्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभीत्यभिनया भयात्रातुं दातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव हि चरणावेव निपुणौ हरिस्त्वामाराध्य
प्रणतजनसौभाग्यजननीं पुरानारी भूत्वा पुररिपुमपि क्षोभमनयत् स्मरोऽपि त्वां नत्वा रतिनयनलेह्येन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महताम् धनुः पौष्पं मौर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तो मलयमरुदायो धनरथः तथाप्येकः सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गते लब्ध्वा जगदिदमनङ्गो विजयते त्वणत्काञ्चीदाम परिकलभकुम्भस्तननता परिक्षीणा मध्ये परिणतशरच्चन्द्रवदना धनुर्बाणान् पाशं शृणिमपि दधाना करतलैः पुरस्तादास्तान्नः पुरमथितुराहो पुरुषिका सुधा सिन्धोर्मध्ये सुरविटपि वाटी परिवृते मणिद्वीपे नीपो पवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयां भजन्ति त्वां धन्याः कतिचन चिदानन्दलहरीम् महीं मौलाधारे कमपि मणिपूरे हुतवहं स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपथं सहस्रारे पद्मे सह रहसि पत्या विहरसे सुधाधारासारैः चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नाय महसः अवाप्य स्वां भूमिं भुजगनिभमध्युष्टवलयम् स्वमात्मानं कृत्वा स्वपिषि कुलकुण्डे कुहरिणि चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोः नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशत् वसुदलकलाश्रत्रिवलयत्रिरेकाभिः सार्धम् तव शरणकोणाः परिणताः त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदा लोकौत्सुक्यात् अमरललनायान्ति मनसा तपोभिर्दुष्प्रापाम् अपि गिरिशसायुज्य पदवीम् नरौ वर्षीयांसं नयनविरसन्नर्मसुजडम् तवापाङ्गालोके पतितमनुधावन्ति शतशः गलद्वेणीबन्धाः कुचकलशविस्रस्तसत्सिचयाः हठात् तृप्यत्काञ्च्यो विगलितदुकूला युवतयः क्षितौ 50 द्विसमधिकपञ्चाशदुदके हुताशे 62 चतुरधिकपञ्चाशदनिले दिवि 30 मनसि च 64 ये मयूखास्तेषामप्युपरि तव पादाम्बुजयुगम् शरज्योत्स्ना शुद्धां शशियुतजटाजूटमकुटां
वरत्रासत्राणस्फटिकघटिका पुस्तककराम् सकृन्नत्वा नत्वा कथमिव सतां सन्निदधते मधुक्षीरद्राक्षा मधुरिमधुरीणाः फणितयः कवीन्द्राणां चेतः कमलवनबालातपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवतीम् विरिञ्चि प्रेयस्याः तरुणतरशृङ्गारलहरी गभीराभिर्वाग्भिः विदधति सतां रञ्जनममी सवित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वशिन्याद्याभिस्त्वां सह जननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरैः तनुच्छायाभिस्ते तरुणतरणिश्रीशकरणिभिः दिवं सर्वामुर्वीम् अरुणिमणिमग्नां स्मरति यः भवन्त्यस्यत्र वनहरिणस्रालीननयनाः सहोर्वश्यावश्याः कति कति न गीर्वाणगणिकाः मुखं बिन्दुं कृत्वा कुचयुगमधस्तस्य तदधः हरार्धन्धयायेभ्यः हरमहिषिते मन्मथकलाम् ससद्यः संक्षोभं नयति वनिता इत्यतिलघु त्रिलोकीमप्याशु भ्रमयति रवीन्दुस्तनयुगाम् किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसं हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधादहारतिरया तटिल्लेखा तन्वीं तपनशशिवैश्वानरमयीं निषण्णां षण्णामप्युपरि कमलानां तव कलाम् महापद्माटव्यां हृदितमलमायेन मनसा महान्तः पश्यन्तः दधति परमाह्लादलहरीम् भवानि त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदाम् त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्धं शम्भोः अपरमपि शङ्के हृतमभूत् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्यामानम्रम् कुटिलशशिचूडालमकुटं जगत्सूते धाता हरिरवति रुद्रः प्रपयते तिरस्कुर्वन्नेतत् स्वमपि वपुरीशस्तिरयति तदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवः तवाज्ञामालम्ब्य तवाज्ञामालम्ब्य क्षणचलितयोर्भ्रूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे
भवेत् पूजा पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादोद्वहनमणिपीठस्य निकटे स्थिता ह्येते शश्वत् मुकुलितकरोत्तं समकुटाः विरिञ्चिः पञ्चत्वौ व्रजति हरिराप्नोति विरतिं विनाशङ्कीनाशः भजति धनतो याति निधनं विदन्द्री माहेन्द्री विततिरभिसम्मीलतदृशा महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ चपूचल्पशिल्पं सकलमपि मुद्रा विरचना कतिः प्रादक्षिण्यक्रमणमशनाद्याहुतिविधिः प्रणामः संवेशः सुखमखिलमात्मार्पणदृशा सपर्यापर्यायस्तव भवतु यन्मे विलसितम् सुधामप्यास्वाद्य प्रतिभयजरा नृत्यहरिणीं बिभत्यन्ते विश्वे विधिशतमगात्यादिविशदः करालयक्ष्वेलं कबलितवतः कालकलना न शम्भोस्तन्मूलन् तव जननिताटङ्कमहिमा किरीटौ वैरिञ्चं परिहरपुरः कैटभभितः कठोरे कोटीरे स्खलसि जहिजं भारिमकुटं प्रणम्रेष्वेते शो प्रसभमुपयातस्य भवनं भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते स्वदेहोद्भूताभिः कृणिभिरनिमात्याभिरभितः निषेव्ये नित्ये त्वामहमिति सदा भावयति यः किमाश्चर्यन्तस्य त्रिनयनसंसृद्धिन्द्रुनयतः महासंवर्ताग्निः विरचयति नीराजनविधिं चतुष्षष्ट्या तन्द्रैः सकलमतिसन्धाय भुवनं स्थितस्तत्तत्सिद्धिप्रसवपरतन्त्रैः पशुपतिः पुनस्त्वन्निर्बन्धादखिलपुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलमवातीतरदितं शिवः शक्तिः कामः स्थितिरदरविश् शीतकिरणः स्मरोऽहं सशक्रस्तदनुज परमारहरयः अमीहृल्लेखाभिः स्त्रीसुरभिरवासानेषु घटिता भजन्ते वर्णास्ते तव जननी नामावयवतां स्मरयो निर्लक्ष्मीन् त्रितयमिदमादौ तव मनो निधायैके नित्ये निरवधिमः भोगरसिकाः भजन्ति त्वां चिन्ता मणिगुणनिबद्धाक्षवलयाः शिवाग्नौ जुह्वन्त सुरभिकृतधाराहुतिशतैः शरीरं त्वं शम्भोः शशिमिहिरवक्षोरुहयुगं तवात्मानं मन्ये भगवति नवात्मा नमनघम् अतक्षेक्षीत् अभयमुभयासाधरणतया स्थितः सम्बन्धो वां
समरसपरानन्दपरयोः मनस्त्वौ व्योमत्वं मरुदसि मरुत्सारथिरसि त्वमापस्त्वं भूमिस्त्वयि परिणतायां न हि परं त्वमेव स्वात्मानं परिणमयुतो विश्ववपुषा चिदानन्दाकारं शिवयुवति भावेन बिभृशे तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भो वन्दे परिमिलितपार्श्वं परचिता यमाराध्यन् भक्त्या रविशशिशुचीनामविषये निरालोके लोके निवसति हि भालोकभुवने विशुद्धौ ते शुद्ध्यः स्फटिकविशदौ व्योमजनकम् शिवं सेवे देवीमपि शिवसमानव्यवसितां ययोः कान्त्याः ह्यान्त्याः शशिकिरणसारूप्य सरणेर्विध विधादान्ध्रत्वान्ता विलसति चकोरीव जगति समुन्मीलत्संवे कमल कमलमकरन्दैकरसिकं भजेऽहं सत्त्वं किमपि महतां मानसचरं दशगुणितविद्या परिणति यदा दत्ते दोषाद् गुणमखिलमद्यप्यः पय इव तव स्वादिष्ठाने उत वहमधिष्ठाय निरतं तमीडे संवर्तं जननि महतीं तां च समयां यदा लोके लोकादकति महति क्रोधकलिते दयार्द्राया दृष्टिः शिशिरमुपचारं रचयति तटित्वन्तं शक्त्या तिमिरपरिपन्तिः स्फुरनया स्फुरन्नानारत्नाभरणपरिणदेन्द्रधनुषं तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनं तवाधारे मूले सहसमयया लास्यपरया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेधाभ्या अदयविधिमुत्तिष्य दययाः सदा सनाधाभ्याजग्ने जनकजननीमज्जगदितं गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः सनीडे चूलबं चन्द्रशकलं धनुःशौनासीरं किमिति न निभत्नाति दिशनां दुनोधुत्वान्तन्नः स्तुलिददडितेन्द्रीवरवनं घनस्निग्धश्लक्ष्णं चिकुरनिकुरुम्बं तव शिवे यदीयै सौरभ्यं मुपलब्धुं सुमनसः वसन्त्यस्मिन् मन्ये वसमतनवाटी विटपिनां तनोदुःक्षेमन्नः स्तव वदन सौन्दर्यलकरी परिवाहस्रोतः सरनिरिव सीमन्दसरणिः वहन्ति सिन्दूरं प्रबलकपरिभारतिमिरत्विषां बृन्दैर्बन्दी कृतमिव नवीनार्ककिरणम् अराळैः स्वाभाव्या तडिकलभ श्रीभिरडकैः परीतन्ते
वक्त्रं परिहसति पङ्केरुहरुचिं धरस्मेरे यस्मिन् दशनरुचि किञ्चल्करुचिरे सुगन्धौ माद्यन्ति स्मरदहनं चक्षुर्मधुलिहः ललाडल्लावण्यद्युति विमलमाभाति तव यत्त्वदीयं तन्मन्ये मकुटघटितं चन्द्रशकलं विपर्यासन्यासा धूपयमभिसम्भूय च मितक सुधालेपस्यूतिः परिणमतिराक हिमकरः भ्रुवौ भुक्ने किञ्चित् भुवनभयभङ्कव्य व्यसनिनी त्वदीये नेत्राभ्यां मधुकरचुरिभ्यां धृतगुणं धनुर्मन्ये स्वीये तरघरगृहीतं रतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुने अहस्सूते सव्यं तव नयनमर्कात्मकतया क्रियामावामन्ते सृजति रजनीनायकतया तृतीया ते दृष्टिः धरणदि हेमाम्बुजरुचिः समाधत्ते सन्ध्या दिवसनिशयोरन्तरचरीं विशाला कल्याणी स्फुटरुचिरयोध्या कुवलयैः कृपाधारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगरविस्तार विजया ध्रुवन्तत्तन्नामव्यहरणयोग्या विजयते कवीनां सन्दर्पस्तभकमकरदैकरसिकं कडाक्षव्याक्षिप्य भ्रमरकलभौ कर्णयुगलम् अमुञ्चन्तौ दृष्ट्वा तव नवरसास्वादतरिला वसूया संसर्गा हळिकनयनं किञ्चिदरुणम् शिवे शृङ्गारार्द्रा दधिचरजने कुत्सनपरा सरोषा गङ्गायां गिरिशचरिते विस्मयवती हराहिभ्यो बीता सरसिरुगसौभाग्यजयनी सखीषु स्मेराते मयि जननि दृष्टिः सकरुणा गते कर्णाभ्यर्णं गरुत इव पक्ष्मानि दधति पुरां पेतुश्चित्त प्रशमरसविद्रावणफले इमे नेत्रे गोत्राधरपतिकुलोत्तं सकलिके तवा कर्णाकृष्ट स्मरशरबिमा विलासङ्कलयतः विभक्तत्रैवर्ण्यं व्यतिकरितलीलाञ्चनतया विभाति त्वन्नेत्रत्रिदयमिद ईशानदयिते पुनः स्रष्टुं देवान् द्रिहिण हरिरुद्रानुपरतान् रजसत्वं बिभ्रत् तम इति गुणान् त्रिदयमिव पवित्रीकर्तुन्नः पशुपतिपराधीन हृदये दयामित्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः न दशो नो गङ्गा तपनन्तनयोदिध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि सम्भेदमनघम् निमेषोन्मेषाभ्यां
प्रलयमुदयैयाति जगति तभेत्याहुः सन्तः धरणिधर राजन्यतनये त्वदुन्मेषाज्जातं जगदिदमशेषं प्रलयतः परित्रातुं शङ्के परिहृदनिमेषास्तव दृशः तवापर्णे कर्णे जपनयन पैशून्यचकिता निलीयन्ते तो ये नियतमनिशेषा शफरिकाः इयञ्च श्रीबद्धच्छथपुटकवाटं कवलकुवलयं जघाति प्रत्यूषे निशिचनिविकटय्य प्रविशति दृशाध्रागीयस्य दरदलितनीलोत्पलरुचा तवीयां सन्तीनं स्नपय कृपया मामपि शिवे अनेनायन्दन्यो भवति न च ते हानिर्यता वने वा कर्म्ये वा समकरनिपातो हिमकरः आरालन्ते पाली युगलमगराजन्यतनये न केशामादत्ते कुसुमशरकोदण्डकुतुकं तिरश्चीनो यत्र श्रवणपथमुल्लङ्घ्य विलसन् अपाङ्गौ यासङ्गः दिशति शरसन्धानदिषणाम् स्फुरद्गण्डाभोगप्रतिफलितताटङ्कयुगलं चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथं यमारुह्य दृह्यत् यवनिरथं मर्केन्दुचरणं महावीरो मारः प्रमथपतये सञ्चितवते सरस्वत्या सूक्तिः अमृतलहरी कौशलहरीः पिबन्त्या शर्वाणि श्रवणचुलुकाभ्यामविरलं चमत्काराश्लाघा चलितशिरसः कुण्डलगणः झनत्कारैस्तारैः प्रतिवचनमाचष्ट इव ते असौ नासा वंशः तुहिनगिरिवंशध्वजपटे त्वदीयो नेदीयः फलतु फलमस्माकमुचितं वहत्यन्तर्मुक्ताः शिशिरकरनिश्वासगलितं समृद्ध्या यत्तासां बहिरपि च मुक्तामनिधरः प्रकृत्या रक्तायाः तव सुदति दन्तच्छदरुचेः प्रवक्ष्ये सादृश्यं जनयतु पलौ विद्रुमलता न बिम्बं तद्बिम्ब प्रतिफलनरागाद्रणुरितं प्रतिफलरागाद्रुणितं तुलामद्यारोढुं कथमिव विलज्जेत कलया स्मितज्योत्स्नाजालं तव वदनचन्द्रस्य पिबतां चकोराणामासीत् अधिरसतया चञ्चुजटिमाम् अतस्ते शीतांशोः अमृतलहरीं म्लाम्लरुचयः पिबन्ति स्वच्छन्दं निशि भृशं काञ्चिगधिया
अविश्रान्तं पत्युः गुणगणकथाम्रेडन जपा पुष्पच्छाया तव जननि जिह्वा जयति सा यदग्रासीनायाः स्फटिकदृशतच्छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषाम् रणे जित्वा दैत्यान् अपहृतशिरस्त्रैकवचिभिः निवृत्तैश्चण्डां शत्रिपुरहर निर्माल्य विमुखैः विशाखेन्द्रोपेन्द्रैः शिशिविशदकर्पूरशकलाः विलीयन्ते मातः तव वदनताम्बूलकबलाः विपञ्च्या गायन्ति विविधमपदान् पशुपतेः त्वयारब्धे वक्तुं चलितशिरसा साधुवचने तदीयैर्माधुर्यै अलपिततन्त्री कलरवां निजांवाणी निचुलयति चोलेन निभृतम् कराग्रेण स्पृष्टं दुहिनगिरिना वत्सलतया गिरीशेणोदस्थं मुहुरधरपानाकुलतया कराग्राह्यं शम्भोः मुखमुकुरवृन्दं गिरिसुते कथं कारं भ्रूमः तव चिपुकमौपम्यरहितं भुजाश्लेषा नित्यं पुरतमयितुं कण्ठकवती तव ग्रीवादत्थे मुखकमलनालाश्रियमियं स्वतश्वेता काला गरुबगुलजम्बालमलिना मृणालीलालित्यं वहति यदधोघारलतिका घलेरेकास्तिस्रः गतिगमकगीतैकनिपुणे विवाहव्यानद्ध प्रगुणगुणसंख्या प्रतिभुवः विराजन्ते नानाविधमधुररागाकरभुवां त्रयाणां ग्रामाणां स्थितिनियमसीमान इव ते मृणाली मृद्वीनां तव भुजलतानां च दर्शनां चतुर्भिः सौन्दर्यं सरसिजभवस्तौति वदनैः नखेभ्यः सन्त्रस्यन् प्रथममथनादन्तकरिपोः चतुर्णां शेषाणां समभयहस्तार्पणधिया नखानामुद्योतैः नवनलिनरागौ विहसतां कराणान्ते कान्तिं कथयामः कथमुमे कयाचिद्वा साम्यं भजतु कलया हन्तकमलं यदि क्रीडल्लक्ष्मी चरणतललाक्षारसचनं समं देवी स्कन्दद्विपवदनपीतं स्तनयुगं तवेदौ नः खेदं हरतु सततं प्रश्नुतमुखं यदालोक्याशङ्का कुलितहृदयो हासजनकः स्वकुम्भौ हेरम्बः परिमृशति हस्तेन झटिति
अमूते वक्षोजौ अमृतरसमानिक्य कुतुपौ न सन्देहस्पन्दः नखपतिपताके मनसि नः पिबन्तौ तौ यस्मात् अभिदितवधूसङ्गरसिकौ कुमारावत्यापि विरदवदन क्रौञ्जदलनौ वहत्यम्बस्तम्भे रमव धनुज कुम्भः प्रकृतिभिः समारब्धा मुक्ता मणिभिरमलां कारलतिकां कुचा भोगो बिम्बाधररुचिपिरन्तः शिव शफलितां प्रतापव्यामिश्रां पुरतमयितुः कीर्तिमिव ते तव स्तन्यं मन्ये धरणिधर कन्ये हृदयतः पयः पारावारः परिवहति सारस्वतमिव दयावत्या दत्तं द्रविडशिशुरस्वाद्यस्तव यत् कवीनां प्रौढानां मजनिकमनीयः कवयिता हरे क्रोध ज्वाला वलिभिरवलीडेन वपुषा अबीरे तेनाभि सरसि कृत संघो मनसि जह समुत्तस्तौ तस्मात् अचलतनये धूमलतिका जनस्तां जानीते तव जननि रोमावलिरिति यदेतत्कालिन्दी तनुतरतरङ्गाकृति शिवे ऋषे मध्ये किञ्चित् जननि तव यद्भाति सुधियां विमर्दादन्योन्यं कुचकलशयोरन्तरगतं तनुभूतौ व्योमप्रविश दिवनाभिङ्कुहरिणीम् तिरो गंगावर्तः तनमुकुलरोमावलिलथ कलावालङ्कुण्डं कुसुमशरतेजोहुतभुजः रते लीलागारं किमपि तव नाभिर्गिरिसुते विलत्वारं सिद्धेः गिरिशनयनाना विजयते निसर्गक्षीणस्य तनतडबरे नक्लमजुषः नमन्मूर्ते नारी तिलकशनकैस्तृट्यतैव चिरन्ते मध्यस्य त्रिडिततटिनी तीरतरुणा समावस्थास्तेम्नः भवतु कुशलं शैलतनये कुचौ सत्यस्विद्यत् हठघटितकूर्पासभितुरौ कषण्ठौ धोर्मूले कनककलशाभौ कलयत तव त्रादुम्भङ्कात् अलमिति वलग्नं तनुभुवा त्रिधा नद्धन् देवी त्रिवलिवलवली वल्लिभिरिव गुरुत्वौ विस्तारं शिथिधरपतिः पार्वती निजात् निधम्भादाचित्य त्वयि हरणरूपेण निधते अतस्ते विस्तीर्णः गुरुरयमशोषा वसुमतीं नितम्बप्राग्भारः तनघयति लघुत्वं नयति च हरीन्द्राणां शुण्डान् कनककदलीकाण्डपटलीम् उभाभ्यामोरुभ्याम् उभयमपि निर्जित्य भवति सुवृद्धाभ्यां पत्युः प्रणतिकठिनाभ्यां गिरिसुते विधिज्ञे जानुभ्यां विभुतकरिकुम्भत्वयमसि परा जेतुं रुद्रं
द्विगुणशः शरगर्भौ गिरिसुते निषङ्गौ जङ्घेते विषमविशिखो बाढमकृत यदग्रे दृश्यन्ते तशरफलाः पादयुगली नखाकृच्छन्मानः सुरमकुटशाणैक निशिताः श्रुतीनामूदानः ददति तव यौ शेखरतय ममाप्येतौ मातः शिरसि दयया धेहि चरणौ ययोः पाद्यं पातः पशुपतिजटाजूटतटिनी ययो लाक्षालक्ष्मीः अरुणहरिचूडामणिरुचिः नमो वाकं ब्रूमः नयनरमणीयाय पदयोः तवास्मै ध्वन्त्वाय स्फुटरुचिरसालक्तकवते असूयत्यत्यन्तं यदभिहननाय स्पृहयते पशूनामीशानः प्रमदवनकङ्केलिसरवे मृषा कृत्वा गोत्रस्खलनमथ वैलक्ष्यनमितं ललाटे भर्तारं चरणकमले ताडयति ते चिरादन्तशल्यं दहनकृतमुन्मूलितवता तुलाकोटिक्वाणैः किलिकिलितमीशानरिपुनाम् हिमानि हन्तव्यं हिमगिरिनिवासैकचतुरौ निशायां निद्राणां निशिचरमभागे च विशतौ वरलक्ष्मीपात्रं श्रियमतिसृजन्तौ समयिनां सरोजन्त्वत्पादौ जननि जयतश्चित्रमिह किम् पदन्ते कीर्तीनां प्रपतमपतन् देवि विपदां कथन्नीतं सद्भिः कठिनकमठी कर्परतुलां कतौ वा बाहुभ्याम् उभयमनकाले पुरभिता यदा धायन्यस्तं तृषदितयमानेन मनसा नखैर्नाकस्त्रीणां करकमलसङ्कोच शशिभिः तरुणां दिव्यानां हसतैव ते चण्डीचरणौ फलानि स्वस्तेभ्यः किसलयकराग्रेण दततां धरित्रेभ्यो भद्रां श्रियमनिशमह्नाय दततौ ददाने दीनेभ्यः श्रियमनिशमाशानु सदृशीम् अमन्थं सौन्दर्यप्रकरमकरन्धौ विकिरति तवास्मिन् मन्दारस्तबकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणश्चरणतां पदन्यासक्रीडा परिचयमिवारब्धु मनसः स्खलन्तस्ते खेलं भवनकलहंसा नः जहति अतस्तेषां शिक्षां सुभगमणिमञ्जीररणितच्चला दाचक्षाणं चरणकमलं चारुचरिते कथास्ते मञ्चत्वं द्रुहिण हरिरुद्रेश्वर भृतः शिवस्वच्छाय घटित कपट प्रच्छद पटः त्वदीयानां भासां प्रतिफलन रागारुणतया
शरीरी शृङ्गारः रस इव दृशान् धोक्ति कुतुकम् आरालाकेशेषु प्रकृतिरसरला मन्दहसिते शरीषा भाचित्ते दृशदुफलरोभाकुचतटे वृषन्थन्वी मध्ये पृथुरुरसिजाहुरोहविषये जगत्रातुं शम्भोः जयति करुणा काचिदरुणाम् कलङ्ककस्तूरी रजनिकरबिम्बं जलमयं कलाभिः कर्पूरैः मरकतकरण्डन्निपीडितम् अतस्त्वद्भोगेन प्रतिदिनमिदं रिक्तगुहरं विधिर्भूयो भूयो निपीडयति नूनं तव कृते पुरारातेरन्तः पुरमसि ततत्त्वच्चरणयोः सपर्यामर्यादा तरलकरणानाम सुलभा तथा हेते नीताः शतमकमुखा सिद्धिमतुलाम् तव द्वारो भान्तस्थितिभिरनिमाध्याभिरमराः कलत्रौ वैद्धारं कति कति भजन्ते न कवयः श्रियो देव्याः को वा न भवति पथिकैरपि धनैः महादेवं हित्वा तव सति सती नाम चरमे कुचाभ्यामासङ्गः कुरवकतरोरप्य सुलभः गिरामाहुर्देवीं त्रिहिनगृहिणीमागमविदः हरेः पत्नीं पद्मां हर सहचरीमद्रितनयां तुरीया कापि त्वं दुरिधिकमणिः सीममहिमा महामाया विश्वं भ्रमयसि परब्रह्म महिषी कथा काले मातः कथय कलितालक्तकरसं पिबेयौ विद्यार्थी तव चरणनिर्नेजनजलम् प्रकृत्या मूकाणाम् अपि च कविताकारणतया कदा धत्ते वाणी मुखकमलताम्बूल रसताम् सरस्वत्या लक्ष्म्या विधिहरिसपत्न्यो विहरते रतिः पातिव्रत्यं शिथिलयति रम्येन वपुषा चिरञ्जीवन्नेव क्षपितपशुपाशौ यदिकरः परानन्दाभिज्ञं रसयति रसं त्वद्भजनवान् प्रदीपज्वालाभिः दिवसकरनीराजनविधिः सुधासूतेश्चन्द्रो फलजललवैरध्यरचना स्वकीयैरम्बोभिः सलिलनिधिः सौहित्यकरणं त्वदीयाभिर्वाग्भिः तव जननि वाचां स्तुतिरियम् इति श्रीमत्परमहंस परिव्राजकाचार्यस्य श्रीगोविन्द भगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्कर भगवतः कृतौ सौन्दर्यलहरी सम्पूर्णम् ॐ तत्सत्
सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बिके गौरी नारायणे नमोस्तुते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बिके गौरी नारायणे नमोस्तुते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बिके गौरी नारायणे नमोस्तुते